सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् कस्यचित् महात्मनः प्रवचनकार्यक्रमः प्रवर्तमानः आसीत्। कार्यक्रमे बहवः भागं वहन्ति स्म। अहङ्कारद्वेषलोभमोहादीन् त्यक्त्वा सात्विकं जीवनं यापनीयम् इति सः जनान् उपदिशति स्म। तस्य उपदेशवचनेषु बहवः महतीं श्रद्धां प्रदर्शयन्ति स्म। अथ कदाचित् कश्चन श्रोता महात्मानम् उपसर्प्य अपृच्छत्, महोदय, भवतः प्रवचनं तु प्रतिदिनं श्रद्धया शृणोमि अहं, किन्तु ततः मयि कापि प्रगतिः तु न जाता, किमर्थम् एवम् इति। तदा महात्मा तम् अपृच्छत्, भवान् कुतः आगच्छति इति। इतः अनतिदूरे स्थितात् ग्रामात् आगच्छामि श्रीमन्, तेन श्रोत्रा उक्तम्। साधु, भवतः ग्रामः कथं प्राप्तुं शक्यः? महात्मना पृष्टम्। इतः गमनाय कश्चन मार्गः अस्ति, तम् अनुसृत्य पादाभ्याम्, अश्वशकटेन, वृषभशकटेन वा गमनेन मम ग्रामः प्राप्तुं शक्यः। अत्रैव उपविश्य भवतः ग्रामः प्राप्तुं शक्यः किम्? तत् कथं शक्यं? ग्रामं प्राप्तुं यानादिकम् आश्रयणीयं, पादाभ्यां वा गन्तव्यं। ग्रामः कथं प्राप्तुं शक्यः इति विवरणस्य श्रवणात् किं भवद्ग्रामः प्राप्येत? तत् श्रुत्वा सः श्रोता हसन् अवदत्, तत् कथं सम्भवेत्? ग्रामः प्राप्तव्यः चेत् तत्सम्बद्धः मार्गः क्रमणीयः एव। मार्गस्य अनुसरणात् ऋते ग्रामः कथमपि न प्राप्येत। एवमेव भवति जीवने प्रगतिप्राप्तिः अपि। यथा भवद्ग्रामं प्राप्तुं विभिन्नाः मार्गाः स्युः, तथा प्रगतिं प्राप्तुम् अपि केचन मार्गाः भवितुमर्हन्ति। तेषु कोऽपि मार्गः अनुस्रीयेत चेदेव प्रगतिः प्राप्येत। केवलेन उपदेशश्रवणेन न किमपि प्रयोजनं। कश्चन मार्गः अनुस्रियताम्, मार्गानुगुणं फलं प्राप्येत। मार्गमेव अननुसृत्य प्रगतिप्राप्तीच्छाकारणं न उचितम् इति बोधितवान् सः महात्मा।